నారాయణీయం దశకం 41. వ్రజేశ్వరः సౌరివచో నిశమ్య సమావ్రజన్నధ్వనిభీతచేతాः నిష్పష్టనిశ్శేషతరుం నిరీక్ష్య కంచిత్ పదార్థం శరణం గతస్త్వాం నిశమ్య గోపీవచనాదుదంతం సర్వేపి గోపా భయవిస్మయాందాः त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेथ कुटारकृत्तं त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलन्नुच्चतरो हि धूमः शङ्कामदाधागरवः किमेषः किं चान्दनो गौल्गुलवोऽथ वेति मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद्भवतामपि स्यात् युत्युल्लपन्वल्लवतल्लजेभ्यः त्वं पूतनामातनुथा सुगन्धिं चित्रं पिशाच्यानहतः कुमारः चित्रं पुरैवाकतिसौरिणेदम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसेऽन्यमाङ्क्षीत् दिने दिनेथ प्रतिवृद्धलक्ष्मीः अक्षीणमाङ्गल्यशतो व्रजोऽयं भवन्निवासादयि वासुदेव प्रमोदसान्द्रः परितो विरेजे गृहेषु ते कोमलरूपहासा मितः कथा सङ्कुलिता कमन्यः कृत्येषु कृत्येषु भवन्निरीक्षा समागतः प्रत्यहमत्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन ये हि मामित्युपसार्य पाणिं त्वयि स किं न कृतं वधूभिः भवद्वपुस्पर्शनकौतुकेन करात्करं गोपवधूजनेन नीतस्त्वमात्रा माताम्रसरोजमाला व्यालं विलोलं बतुलामलासीः निपाययन्ति स्तनमङ्कगं त्वां विलोकयन्ति वदनं हसन्ति दशां यशोदा कथमां न भेजे सतादृशः पाहि हरे गदान्मां नारायण अखिलगुरो भगवन्नमस्ते कृष्णार्पणमस्तु।